वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं
वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं
वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं
प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं
देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं
वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं
वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात्
वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं भर्गो देवस्य धीमहि क्लीं धियो यो नः प्रचोदयात् क्लीं क्लीं भूर्भुवः स्वः क्लीं तस्य वितुर्विरेण्यं